नमो नमः। सर्वेषां शुभस्वागतम्। अद्य अस्माकं देशस्य यशस्वी प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयस्य स्फूर्तिदायकाः सन्देशाः भवन्ति। तेषु एकं सन्देशम् अद्य श्रावयितुम् इच्छामि। भो मित्राणि, भवन्तः सावधानतया शृण्वन्तु इति प्रार्थनां करोमि। विषयः अस्ति देशस्य स्फूर्तिदायकः मन्त्रः वन्दे मातरम्। देशस्य स्फूर्तिदायकः मन्त्रः वन्दे मातरम्। वन्दे मातरं गीतं स्फूर्तिदायकः महामन्त्रः इति प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयः अकथयत्। स्वातन्त्र्यसङ्ग्रामे भारतीयानां कण्ठरूपेण स्थितम् इदं महोन्नतगेयम् इति स महोदयः प्राशंसयत्। राष्ट्रीयगीतस्य वन्दे मातरम् इत्यस्य 50 वर्षसम्पूर्तेः अवसरम् उपलक्ष्य प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयः शुक्रवासरे इंदिरा गांधी अंतर्दौवारिक सभाभवने स्मारकचीटिकां प्रत्येकनाणकञ्च प्राकटयत्। आवर्षं जायमानानाम् उत्सवानामपि प्रारम्भः तेन महोदयेन कृतः अस्ति। अस्मिन् सन्दर्भे प्रधानमन्त्री अकथयत् यत् वन्दे मातरं गेयं नास्ति, भारतीयानाम् असाध्यं संयमः किमपि नास्ति इति कथ्यमानं धैर्यम् अस्ति इदं गीतम्। एकः मन्त्रः, स्वप्नः, सङ्कल्पश्च प्रत्येकं तपसः स्फूर्तिदायकम् इदं गेयम्। आयुधेन शत्रवः अस्माकं देशस्य उपरि युद्धकरणसमये देशः दुर्गामातुः अवतारधारणं विश्वं सर्वम् अपश्यतीति प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयः अकथयत्। देशस्य स्वातन्त्र्यसङ्ग्रामे प्रजानां कण्ठस्वरः अस्ति इदं वन्दे मातरम्। प्रत्येकं भारतीयस्य भावोद्वेगानां प्रतिबिम्बकं गीतम् अस्ति वन्दे मातरम्। 1938 मध्ये आत्मनः एकस्य भागस्य पृथक्करणवत् अस्य गेयस्य मुख्यानि चरणानि अपाकुर्वन् वन्दे मातरं विभक्तम् अभवत्। अनेन देशस्य विभाजनस्यापि बीजावापनं जातम्। अस्य गेयस्य अन्यायः किमर्थं जातः इति युवानः जानीयुः। तेन विभजनवादेन देशस्य इदानीम् अपि प्रमादः तिष्ठति इति प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयः अकथयत्। अतः हे मित्राणि, प्रियछात्राः, प्रतिदिनं वयं सम्पूर्णस्य वन्दे मातर गेयस्य गीतस्य वा गानं कुर्मः। स्वदेशभक्तिं, राष्ट्रभक्तिं, स्वधैर्यशक्तिं च प्रकटयामः इति विनिवेद्य नमामि। नमस्कारः, धन्यवादाः।